जय श्री कुल देवता। संकट, रोग, शत्रु और दरिद्रता से मुक्ति के लिए इस शक्तिशाली शनि स्तोत्र का श्रद्धा से श्रवण करें। इस स्तोत्र के 11 पाठ सुनने से धन और व्यापार में वृद्धि होती है, नकारात्मक प्रभाव शांत होते हैं और जीवन में स्थिरता आती है। तो आइए प्रारंभ करते हैं इस पाठ को। श्री शनि स्तोत्रम नीलांजन समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड संभूतम तम नमामि शनैश्चरम क्रूरदृष्टिं करालास्यं मंदगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मंदचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तंड संभूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मंदगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मंदचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तंड संभूतं
तं नमामि शनैश्चरम्। क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम्। नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरम्। सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरम्। दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरम्। भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरम्। यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित्। मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरम्। प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम्। नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरम्। सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरम्। दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरम्। भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरम्। यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित्। मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरम्। प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरम्। नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरम्। सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरम्।
दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं
ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं
भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं क्रूरदृष्टिं करालास्यं मन्दगत्यं दयानिधिं भक्तानुग्रहकर्तारं तं नमामि शनैश्चरं नीलवस्त्रधरं देवं नीलमाल्योपशोभितं नीलरत्नप्रभं शान्तं तं नमामि शनैश्चरं सूर्यपुत्रं महाभागं कर्मफलप्रदायकं न्यायाधीशं जगन्नाथं तं नमामि शनैश्चरं दण्डपाणिं कृपानाथं कालरूपं भयङ्करं पापिनां दमनं देवं तं नमामि शनैश्चरं भक्तवत्सलमत्युग्रं सर्वपीडानिवारणं दीनबन्धुं कृपासिन्धुं तं नमामि शनैश्चरं यस्य दृष्ट्या विनश्यन्ति दुष्कृतानि नरस्य च तस्य कृपां विना लोके न सुखं विद्यते क्वचित् मन्दचारं महातेजं ग्रहपीडानिवारणं भक्तानां हितकर्तारं तं नमामि शनैश्चरं प्रसन्नो यदि देवोऽयं शनिर्भक्तस्य सर्वदा तदा दुःखं न तस्यास्ति सुखमेव हि सर्वदा श्रीशनिस्तोत्रम् श्रीशनिदेवार्पणमस्तु।